गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिभिः दसाधनम् प्रणो देवी सरस्वती वाजेभिर्वाचिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् जातवेदसे सुनवामसोममराति यतो नितः दिवेदः स नः परिषदति दुर्गानि विश्वानावेव सिन्धुन्दुरितात् यज्ञिः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा ऊश्च पृथिवी बहुलान उर्वी भवातोकायतनया यशय्योः विश्वाणिनो दुर्गः जातवेदः सिन्धुन्ननाव दुरिताधिपर्षिः अग्ने अत्रैवन्मनसा गृणाणोऽस्माकं भवद्भविता धनूनाम् वृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्तात् स नः परिषदति दुर्गानि विश्वास्यामद्देवो अधिदुरिताद्यग्निः प्रत्नोऽसि कमीढ्योऽध्वरेषु सनात्सहोधानप्यच्छदस्ये वाञ्छाग्नेर्धनवं विप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमहिजो निषिद्धं तवेन्द्रविष्णोरनुसञ्चरेमाम् नाकस्य पृष्ठमपि सम्बसानो वैष्णवीं लोक इहमादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहम् अश्वभूर्वामृतमध्यामस्ति नाथ प्रभूतिनीं प्रियं देवी मुहपये शेर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राहारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां दामिवो पद्मये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुतारां तां पत्निनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनश्यतां त्वां वृणे आदित्यवर्णे तमसोऽजि जातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तमायान्तराख्या माख्या अलक्ष्मीः उभयतु मां देवसः कीर्तिश्च मणिना सह प्रातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमध्यं ददातु मे वृत्तिमासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्ध्यं च सर्वान्युन्नुत मे गृहात् गन्धद्वारां दुराधर्ष्यां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां दामिवो पद्मये श्रियम् मनसत्कामवाकोऽतं वाचः सत्यमशीमहि पशूनां रूपवन्नश्च महिषीर्षयधां यथा कर्धमेन प्रजाभूता महि सम्भव कर्धमाम् यं वासय मे कुले मातरं पद्ममालिनीम् आवश्रुदन्तु सिद्धानि चिक्लत्वसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां जष्करणीं जष्टिं सुवर्णां हेममालिनीं
सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महामः आं महावह जातवेदो लक्ष्मीं मर्मकामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषाणहं यस्व च प्रयतो भूत्वा दुहुयादाज्यमन्वहं प्रियपञ्चदशर्थ श्रीकामासततं जपेत् पद्माने पद्महूरो पद्माक्षी पद्मसम्भवे ब्रह्माभजस्व पद्माक्षी येन सौख्यं नमाम्यहम् अश्वधायी गौधायी धनधायी महाधने धनमे दुष्टतां देवी सर्वकामाक्षदेहि मे पुत्रपौत्रं धनं धान्यं वस्तक्षादिकमृतम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम् धनमग्निर्धनं वायुः धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनते सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो महं ददातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्तु कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्सतः वर्षन्तु ते विभावरी दिवो अभ्रस्य मुदतः रोहन्तु सर्वबीजान्यब्रह्मदिवो जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मामहि सन्निधस्त्वा या सा पद्मासनस्था विपुलकटितरी पद्मपत्राय दाक्षी गम्भीरावर्तनाभिस्तरभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यै गजेन्द्रियै मणिकणखचितैः स्नापिता हे मुकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीर्षेरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेवनितां लोकैकदीपां गुरां श्रीमन्मन्दगडाक्षलब्धविवब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सर्दिशां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोभाशुभभीतिमुद्रां करैवहन्ते कमलासनस्थां बालार्ककोटिप्रतिमां त्रिनेत्रां वदेहमाध्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सरसजनलये सरोजहस्ते धवलतराशुकन्दमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे प्रभुवनभूतिकरि प्रसीदमह्यं विष्णुपत्ने क्षमादेवी माधवी माधवप्रियं विष्णो प्रियसखि देवी रामां जञ्चितवल्लभं महादेवी च विद्महे विष्णुपत्नीश्च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्य मायुश्च मारोग्यमावृद्धातु वामानमय्यते धान्यं धनं पशुं भोभद्रलाभं सततं संवत्सरं दीर्घमायुः पञ्चमे मयश्च मे भियञ्च मे नुधावश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे योश्च मे वृथोश्च मे श्रेरञ्च मे रयश्च मरुतञ्च मे अमृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुध्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे शोषा च मे सुधिनञ्च मे ॐ शान्तिः शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् जय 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 गणपति देवा जय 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 गणपति देवा जय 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 गणपति देवा जय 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 गणपति देवा आधा भारती महादेवा आधा भारती महादेवा जय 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 गणपति देवा जय जय जय
गणपति देवा जय गुरुदेवा प्रभु साई देवा
भस्मभूषिताङ्गसाय चन्द्रशेखर भूषिताङ्गसाय चन्द्रशेखर रामं भजो रघुरामं भजो रामं भजो
साई नाम बोलो राम सीताराम बोलो श्याम राधे श्याम बोलो राम सीताराम बोलो श्याम राधे श्याम बोलो राम सीताराम बोलो श्याम राधे श्याम
देसा